मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र समासाश्रयविधिप्रकरणे वयं भवामः। अस्य प्रकरणस्य अस्माकं नवमः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः सूत्रं पठितम् एकतद्धिते च। एकतद्धिते च इति सूत्रस्थः विचारः सर्वोपि समापितः। तत्र तस्य उदाहरणत्वेन एकरूप्यम् एकक्षीरम् इति दृष्टं। ततः सूत्रं ज्ञापोः संज्ञाच्छन्दसोर्बहुलम् इति पठितं। तस्य रेवतिपुत्रः इति तत्र उदाहरणम्, अपि च अजक्षीरम् इति उदाहरणं दृष्टं। तदनन्तरम् अस्माभिः सूत्रं पठितं त्वे च इति। त्वे त्वप्रत्यये ज्ञापोर्ह्रस्वः इति तस्य अर्थः अजत्वम् अजात्वं रोहिणीत्वं रोहिणीत्वम् इति एते प्रयोगाः साधिताः। तदनन्तरम् अस्माभिः सूत्रं पठितं श्यङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति। अस्य सूत्रस्य क्ष्यङन्तस्य पूर्वपदस्य सम्प्रसारणं स्यात् पुत्रपत्योस्तत्पुरुषे पुत्रपत्योः उत्तरपदयोः तत्पुरुषे इति अर्थः दृष्टः। तत्र अस्य सूत्रस्य उदाहरणं यद्वर्तते कौमुदगन्ध्यायाः पुत्रः, ततः अपि पूर्वं एवं तत्र कौमुदगन्ध्यायाः पुत्रः कौमुदगन्धीपुत्रः। कौमुदगन्धीपुत्रः इति यदुदाहरणम् अस्माभिः साधनीयं वर्तते, तस्य उदाहरणस्य रूपसिद्धौ वयं स्मः। तत्र अस्माभिः कौमुदिगन्धिपुत्र एतावत्पर्यन्तं रूपसिद्धेः कश्चन क्रमः दृष्टः। इतः परं कौमुदिगन्धिपुत्रः इत्यत्र कौमुदिगन्धि इत्यत्र धकारोत्तरवर्तीयः इकारः वर्तते, तस्य दीर्घः कर्तव्यः वर्तते। तदर्थं तत्र सूत्रम् अस्माभिः अग्रे द्रष्टव्यं वर्तते। तदर्थं वयं ह्यः अस्माभिः या प्रक्रिया पठिता तस्याः प्रक्रियायाः एकवारं स्मरणं कुर्मः। तां प्रक्रियां संस्मृत्य पुनः अग्रे अस्य सूत्रस्य वयं पठनं करिष्यामः, येन दीर्घः कर्तव्यः वर्तते सम्प्रसारणस्य इति। भवतु। एवञ्च तत्र एतावान् विषयः अस्माभिः गतपाठे पठितः आसीत्। अद्य अस्य समासाश्रयविधिप्रकरणस्य दशमः पाठः भवति आरब्धः। भवतु। एवं तर्हि कौमुदगन्धीपुत्रः इत्यत्र अस्माभिः कथं तत्र प्रक्रिया दृष्टा इति चेत् तदेव कुमुदगन्ध इव गन्धः यस्य सः कुमुदगन्धिः। तत्र
सप्तम्युपमानपूर्वपदस्य बहुव्रीहिर्वाच्यो वाचोत्तरपदलोपः इति बहुव्रीहिः। कुमुदगन्धशब्दे पूर्वपदे उत्तरपदस्य उत्तरस्य गन्धशब्दस्य लोपश्च। एवं किल, कुमुदगन्ध इति अवशिष्यते। उपमानाच्च इति इत्वम् इदं सूत्रं पूर्वं पठितमेव, अतः कुमुदगन्धि इति लभ्यते। कुमुदगन्धेः अपत्यं स्त्री इत्यर्थे तस्यापत्यम् इत्यनेन अण् कुमुदगन्धि अ, परन्तु अणयोरनार्षयोर्गुरूपोत्तमयोः ष्यङ्गोत्रे इत्यनेन सूत्रेण तस्य अणः स्थाने ष्यङ् इति आदेशः। ततः यस्येति च इत्यनेन इकारलोपः। आदिवृद्धिः कौमुदगन्ध या कौमुदगन्ध्या, पुनः यङश्चाप् इत्यनेन चाप् प्रत्ययः कौमुदगन्ध्या। ततः कौमुदगन्ध्या शब्दः इति अस्माकं सविधे लब्धः भवति। ततः कौमुदगन्ध्यायाः पुत्रः इति षष्ठीसमासः। सुब्लुकि सति कौमुदगन्ध्या पुत्र इति स्थिते ष्यङः सम्प्रसारणत्वेन यकारस्य इकारः, तस्य तदुत्तर अकारस्य च सम्प्रसारणाच्च इति पूर्वरूपेण इकारे। एवं खलु, सम्प्रसारणाच्च इत्यनेन पूर्वरूपं कृतम् इकारे सति, नाम इ आ अनयोः स्थाने पूर्वरूपं भवति। ततः कौमुदगन्धिपुत्र इति स्थितिः लब्धा भवति। एतावत्पर्यन्तं या प्रक्रिया अस्ति रूपसिद्धेः, सा प्रक्रिया अस्माभिः गतपाठे चर्चिता एव। इदानीं कौमुदगन्धि इत्यवस्थायां तत्र मया उक्तमासीत् यत्र दीर्घविधायकस्य सूत्रस्य अपेक्षा भविष्यति तत्रैव तस्य सूत्रस्य वयं व्याख्यानं करिष्यामः। अतः वयं पुनः पृष्ठे गच्छन्तः स्मः। सूत्रम् इदं कौमुदगन्धिपुत्रः इत्यत्र कौमुदगन्धि इत्यत्र धकारोत्तरवर्तीयः ईवर्णः, तस्य ईवर्णस्य स्थाने दीर्घः कर्तव्यः इति कृत्वा तस्य दीर्घार्थं यत् सूत्रं वर्तते तत्सूत्रं पुनः पृष्ठे गच्छन्तु। सूत्रम् एवं वर्तते, सम्प्रसारणस्य इति। षष्ठाध्यायस्य तृतीयपादस्य अन्तिमं सूत्रम् इदं भवति। सूत्रे एकमेव पदं सम्प्रसारणस्य इति षष्ठीविभक्तेः एकवचनं तद्भवति। अत्र ढ्रलोपे पूर्वस्य दीर्घोणः इत्यस्मात् पूर्वस्य इति अनुवर्तते। दीर्घः अणः इत्यपि अनुवर्तते। ढ्रलोपे पूर्वस्य दीर्घोणः, ढ्रलोपे इति पदं विहाय पूर्वस्य दीर्घोणः इति सर्वमपि अनुवर्तते। उत्तरपदे इति अधिकारस्तु वर्तते एव। समीचीनम्, अस्तु, भवतु। व्याख्याता किं कथयन्नस्ति तत् पश्यामः। दीर्घ इति नाम सूत्रार्थः आदौ द्रष्टव्यः। किं कथयति, सम्प्रसारणस्य दीर्घः स्यात् उत्तरपदे। समीचीनं, नाम पूर्वपदस्थं सम्प्रसारणकार्यं यदि कृतम् अस्ति अस्माभिः, यणः इक् इति सम्प्रसारणत्वेन कश्चन इक् वर्णः यदि लब्धः वर्तते तस्य दीर्घो भवति कदा, उत्तरपदे परतः, यदा उत्तरपदं किमपि परतः भवति तदा। समीचीनम्। अस्माकं सविधे तादृशी एव स्थितिः खलु लब्धा वर्तते। कौमुदगन्धि इत्यत्र कौमुदगन्ध्या इत्यत्र यकारस्य इ इति सम्प्रसारणं कृतं, तदनन्तरम् इ आ अनयोः पूर्वरूपं कृतं, कौमुदगन्धि इति स्थितम्। एवं किल। तर्हि कौमुदगन्धिपुत्र इत्यवस्थायां तत्र सम्प्रसारणरूपः इवर्णः अपि वर्तते, ततः परतः उत्तरपदमपि वर्तते। एवं किल। अतः सूत्रार्थः यः कृतः, सम्प्रसारणस्य दीर्घः स्यादुत्तरपदे इत्यत्र, तदेव ढ्रलोपे पूर्वस्य दीर्घोणः इत्यतः तदनुवृत्तेः इति भावः, नाम तस्मात् दीर्घः इति अनुवर्तते इति। उत्तरपदे परतः पूर्वस्य दीर्घः भवति इति पूर्वस्य इति तस्यापि अनुवर्तनं स्वीकर्तुं शक्यते, यद्यपि बालमनोरमा कृता तु नोक्तम्। भवतु। उत्तरपदे इति कथयति, अलुगुत्तरपदे इति तदधिकारादिति भावः। समीचीनम्।
इतः अग्रे तु कौमुदगन्ध्यायाः पुत्रः इतः अग्रे अग्रिमा प्रक्रिया तु अस्माभिः पठिता वर्तते। बालमनोरमाव्याख्या अस्माभिः पूर्वमेव पठिता वर्तते। तत्र सम्प्रसारणस्य इति दीर्घे इति एतस्याः पङ्क्तेः प्राक्। अस्तु, तर्हि सूत्रं पठितं, सूत्रस्य अर्थः पठितः। इदानीं तत्र आगच्छन्तु तत्रैव व्याख्या यत्र अस्माभिः त्यक्ता आसीत्। किमुक्तमासीत्? तस्य तदुत्तर अकारस्य च तदुत्तर आकारस्य च कस्य? कौमुदगन्ध्या इत्यत्र आकारः आसीत् खलु। सम्प्रसारणस्य इति पूर्वरूपेण इकारे। तर्हि किं लब्धमासीत्? कौमुदिगन्धिपुत्र इत्यत्र पश्यन्तु अग्रे किं कथयति। सम्प्रसारणस्य इति दीर्घे कौमुदगन्धीपुत्र इति जातं खलु, इति रूपम् इति भावः। नाम एतद् रूपं सिद्ध्यति इति भावः, कौमुदगन्धीपुत्रः। तर्हि कौमुदगन्धीपुत्रः इत्यस्य कः अर्थः? कौमुदगन्ध्या या वर्तते काचित्, कौमुदगन्ध्या का वर्तते इति चेत् तद् अस्माभिः उपरि दृष्टमेव खलु। कुमुदगन्धी यः वर्तते तस्य कुमुदगन्धेः तत्र अपत्यं स्त्री या वर्तते खलु, सा का वर्तते? कौमुदगन्ध्या। समीचीनं। कश्चन वर्तते कुमुदगन्धिः, तस्य अपत्यं स्त्री या वर्तते कौमुदगन्ध्या, तस्याः कौमुदगन्ध्यायाः पुत्रः यः भवति सः भवति कौमुदगन्धीपुत्रः इति। समीचीनम्। अतः उदाहरणानाम् अर्थाः अपि बुद्धौ स्थापनीयाः। पठनेन लाभः तदा। केवला शुष्कारूपसिद्धिः एव अस्माकम् उद्देश्यं न भवति। यदुदाहरणं पठ्यमानं वर्तते तस्य अर्थस्य बुद्धौ सम्यक्तया प्रवेशं कारयित्वा ततः परं तस्य प्रयोगः अपि अस्माभिः कर्तव्यः, अस्माकं व्यवहारे वा अथवा लेखनादिषु वा पठनादिषु वा भाषणादिषु वा भवतु नाम प्रसङ्गं दृष्ट्वा एव व्यवहारः भवति। तत्तु वयं जानीमः। अस्तु, तर्हि कौमुदगन्धीपुत्रः इति प्रयोगः सिद्धः। अग्रे किं कथयति व्याख्याता तत् पश्यामः। कथयति हलः इति दीर्घस्य तु नात्र प्रसक्तिः इति। नाम कौमुदगन्धिपुत्रः इत्यत्र अस्माभिः इकारस्य तत्र दीर्घः कृतः खलु, केन? सम्प्रसारणस्य इत्यनेन सूत्रेण। तत्र हलः इत्यनेनैव दीर्घः भवतु, एवं खलु। अतः अत्र व्याख्यात्राग्रे कः विचारः उच्यमानः वर्तते, तस्य विचारस्य अवगमनाय हलः इति सूत्रस्य तत्र अर्थः सामान्येन अस्माभिः भवति अवगन्तव्यः। तत्र हलः इत्यनेन सूत्रेण उच्यते अङ्गावयवात् हलः परं यत् सम्प्रसारणं तदन्तस्य अङ्गस्य दीर्घः स्यात्। अङ्गं वयं जानीमः, शब्दाधिकारे अङ्गं पठितं वर्तते। समीचीनं। यस्मात् प्रत्यये विधिस्तदादिप्रत्ययेऽङ्गम्। अस्तु, तर्हि अङ्गावयवात् हलः परं यत् सम्प्रसारणं, नाम अङ्गावयवभूतः यः हल् ततः परं यत् सम्प्रसारणं तदन्तस्य अङ्गस्य दीर्घो भवति इति। तेनैव अत्र दीर्घः कर्तव्यः खलु, अथवा कर्तुं शक्यते खलु। कुतः सम्प्रसारणस्य इति पृथक् सूत्रस्य तत्र अपेक्षा वा न वा? तत्र कथयति व्याख्याता। पश्यन्तु, हलः इति दीर्घस्य तु नात्र प्रसक्तिः। कुतः? सम्प्रसारणात् पूर्वस्य हलः, नाम सम्प्रसारणवर्णः यः वर्तते, सम्प्रसारणवर्णः कः वर्तते? इ इति वर्तते खलु। य इत्यस्य स्थाने यः आगतः
पूर्वस्य हलः सम्प्रसारणनिरूपित अङ्गावयवत्वाभावात् इति। नाम सम्प्रसारणनिरूपित अङ्गावयवत्वं तस्य हलः नास्ति। यः हल् अत्र वर्तते सम्प्रसारणात् पूर्वं विद्यमानः। एवं किल? तत्र पश्यन्तु भवन्तः, तत्त्वबोधिन्यां पश्यन्तु। तत्र सः उक्तवान् अस्ति, हलः इति दीर्घोऽत्र न प्रवर्तते, दीर्घः स्यात् उत्तरपदे। प्रत्ययस्य लुकालुप्तत्वेन अङ्गसंज्ञायाः अप्रवृत्तेः सरलतया लिखितवान् अस्ति तत्त्वबोधिनीकारः। यद्यपि अयमेव आशयः उपरि अपि अस्ति, परन्तु तत्त्वबोधिनीकारस्य पङ्क्तिं दृष्ट्वा भवन्तः बालमनोरमा पङ्क्तिं यदि अवगच्छन्ति इतोपि पूर्णतया स्पष्टता भविष्यति। अतः एतद् व्याख्याद्वयमपि सर्वदा सविधे स्थापयन्तु। किं यद्यपि वयं बालमनोरमां पठन्तः स्मः समीचीनं, परन्तु तस्य वस्तुतः नियमः तु एषः अथवा प्रकारः एषः। यदा वयं स्वाध्यायक्रमे प्रविष्टाः भवामः तदा अस्माभिः बहुविधाः यत्नाः कर्तव्याः भवन्ति। केवलम् एकामेव व्याख्यां स्वीकृत्य अहं सर्वमपि अवगमिष्यामि इति नास्ति। भवन्तः विविधानि व्याख्यानानि स्थापयन्तु, प्रौढानि व्याख्यानानि अपि स्थापयन्तु, सरलानि अपि स्थापयन्तु। यतः अस्माकं बोधः किं वाक्यं दृष्ट्वा भविष्यति अथवा कस्य व्याख्यातुः कः प्रकारः वर्तते इति कश्चन सरलतया बोधयति, कश्चन सरलमपि विषयं जटिलीकृत्य बोधयति इति भवति। अतः भाषान्तरे अपि हिन्द्यामपि व्याख्यानानि सन्ति, प्राचीनानि वा अर्वाचीनानि वा, तानि सर्वाणि स्थापनीयानि। अत्र पश्यन्तु, यद्यपि तत्त्वबोधिनी इति प्रौढा व्याख्या इत्युच्यते, परन्तु अत्र वैपरीत्यं जातम् अस्ति। विशिष्टया भाषया बालमनोरमाकारः वदन् अस्ति, तत्त्वबोधिनीकारस्तु अतीव सरलतया भावं बोधयन् अस्ति। किं कथयति? हलः इति दीर्घः अत्र न प्रवर्तते। क्व? कौमुदगन्धी अपि च पुत्रः इत्यवस्थायां। कुतः न प्रवर्तते? यत् प्रत्ययस्य लुकालुप्तत्वेन, कौमुदगन्ध्याः पुत्रः इत्यत्र प्रत्ययः लुप्तः खलु, सः लुकालुप्तः वर्तते। अतः लुकालुप्तत्वेन अङ्गसंज्ञायाः अप्रवृत्तेः न लुमताङ्गस्य इति अस्माभिः पठितं। नाम लुमता यः लुप्तः तन् लुमन्तम् आश्रित्य अङ्गकार्यं न भवति इति। हलः इत्यस्य कृते तु अङ्गमपेक्षितं खलु, तत्तु अङ्गकार्यं करोति। तेन क्रियमाणः दीर्घः अङ्गकार्यभूतः, अतः सः न भवति। कुतः? न लुमताङ्गस्य इति निषेधबलात्। एतत् अवगत्य इदानीं पश्यन्तु उपरि बालमनोरमाकारं। सः किं कथयति? सम्प्रसारणात् पूर्वस्य हलः, किल, सम्प्रसारणात् पूर्वं यः हल् वर्तते, सम्प्रसारणनिरूपित अङ्गावयवत्वाभावात्। नाम सम्प्रसारणनिरूपित अङ्गत्वं तस्य हलः नास्ति। परन्तु कुतः नास्ति इति यदि बालमनोरमाकारः कथयति स्म तर्हि इतोपि विषयः स्पष्टः भवति स्म। यथा तत्त्वबोधिनीकारेण उक्तं, प्रत्ययस्य लुकालुप्तत्वेन तत्र अङ्गसंज्ञायाः प्रवृत्तिः न जायते, अङ्गकार्यत्वं तस्य न भवति इति। न लुमताङ्गस्य अस्माभिः सूत्रं पठितम् एव वर्तते शब्दाधिकारे। अतः अस्य विषयस्य अवगमनाय भवतां क्लेशो न स्यात् इति अहं भावयामि। अतः एव प्रकृते हलः इत्यस्य प्रवृत्तिः न भवति लुमता लुप्तत्वेन इति कृत्वा तत्र सम्प्रसारणस्य इति सूत्रम् आरभ्यते च। तेनैव च दीर्घः अत्र क्रियते। हलः इत्यस्य नास्ति अत्र प्रवृत्तिः। अतः समग्रस्यापि अस्य विचारस्य अवगमनाय हलः इति सूत्रस्य अर्थम् आदौ सम्यक् पश्यन्तु, ततः परमेव अस्य विचारस्य भवताम् अवगमनं भविष्यति। अतः एव मयापि हलः इति सूत्रस्य अर्थः आदौ स्फुटतया भवतां कृते उक्तः, तेन अग्रिमा स्पष्टता यथा स्यात् तथा भवतु। नाम इदानीम् अग्रे किम् उच्यते इति पश्यामः।
कथयति कौमुदगन्धीपतिरिति पुत्रपत्योस्तत्पुरुषे इत्युक्तं खलु क्व शङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे अतः पुत्रशब्दे परतः तत्र शङः सम्प्रसारणम् इत्यस्य सूत्रस्य एकम् उदाहरणं दृष्टम्। इदानीं पतिशब्दे परतः शङः सम्प्रसारणम् अथवा शङन्तस्य सम्प्रसारणस्य उदाहरणम् इदम् अग्रिमं किम् तत्र कौमुदगन्धिपतिरिति उपरि मूले दत्तं खलु कौमुदगन्धीपतिः इति कथयति कौमुदगन्ध्यायाः पतिः इति विग्रहः। तत्र कथयति पूर्ववत् प्रक्रिया नाम यथा कौमुदगन्धीपुत्रः इत्यस्य अस्माभिः प्रक्रिया कृता तद्वत् साक्षात् कौमुदगन्धिपतिः इत्यस्य प्रक्रिया अपि सिद्धा भविष्यति। केवलभेदः कः वर्तते, एकत्र पुत्रशब्दः वर्तते अपरत्र पतिशब्दः वर्तते तावदेव। समीचीनम्। अस्तु तर्हि पश्यामः, एकवारं प्रक्रियां वदामः। किमपि नास्ति, उपरि या प्रक्रिया उक्ता तत्र पुत्रशब्दस्य स्थाने पतिशब्दः योजनीयः तावदेव। समीचीनं। कुमुदगन्धः एव गन्धः यस्य सः कुमुदगन्धिः। सप्तम्यवमानपूर्वपदस्य बहुव्रीहिर्वाच्यो वाचोत्तरपदलोपः इति बहुव्रीहिः। कुमुदगन्धशब्दस्य पूर्वखण्डे उत्तरपदस्य गन्धशब्दस्य लोपश्च उपमानाच्च इति इत्थं कुमुदगन्धेः। तर्हि कः विग्रहः कर्तव्यः अत्र? कुमुदगन्धेः अपत्यं स्त्री, एतावता स एव विग्रहः कर्तव्यः, एवं खलु इत्यर्थे। तस्य अपत्यम् इति अणयोरनार्चयोरुगुरुकोत्तमयोः इति तस्य ष्यङादेशः। यस्य इति इकारलोपः आदिवृद्धिः यङश्चाप् कौमुदगन्ध्या शब्दः इति भावः। समीचीनम्। इतः अग्रे किञ्चित् परिवर्तनं भविष्यति। कथं? कौमुदगन्ध्यायाः पुत्रः इति अस्ति खलु, परन्तु वयम् अत्र पतिशब्दं स्वीकुर्मः। कौमुदगन्ध्यायाः पतिः इति षष्ठीसमासः स्वीकर्तव्यः, एवं खलु। तर्हि तदेव सुब्लुकि कौमुदगन्ध्यापति इति शब्दः लभ्यते इति स्थिते शङः सम्प्रसारणस्य यकारस्य इकारः तस्य तदुत्तरस्य च सम्प्रसारणाच्च इति पूर्वरूपेण इकारे का स्थितिः जायते? कौमुदगन्धिपति ततः सम्प्रसारणस्य इति दीर्घे कौमुदगन्धीपति इति रूपं सस्यऋत्वविसर्गे सति कौमुदगन्धीपतिः इति रूपं सिद्धं भवति। एवम् इति आशयः अस्य वचनस्य कथनस्य। कस्य वचनस्य? पूर्ववत् प्रक्रिया इति। नाम अस्यापि प्रक्रिया पूर्ववत् सर्वापि अवगन्तव्या इत्यर्थः। भवतु कौमुदगन्धीपतिः इत्यपि प्रयोगः सिद्धः। इदानीम् अग्रे पश्यामः। अग्रे किं कथयति? व्याख्यातारं पश्यन्तु। इको ह्रस्वो ञोगालवस्य इति पाक्षिकं ह्रस्वमाशङ्क्याः इति पूर्वं सूत्रं पठितं खलु। किम्? इको ह्रस्वो ञोगालवस्य। किं तस्य अर्थः कः आसीत्? इङन्तस्य अङ्यन्तस्य ह्रस्वः वा स्यात् उत्तरपदे ग्रामणीपुत्रः ग्रामणीपुत्रः। अतः प्रकृते अपि दीर्घः यदा कृतः क्व कौमुदगन्धीपुत्रः इति वा कौमुदगन्धीपतिः इत्यत्र इति वा तत्र यथा ग्रामणीपुत्रः ग्रामणीपुत्रः इति विकल्पेन रूपद्वयम् अस्माभिः साधितं। तर्हि तादृशः पाक्षिकः ह्रस्वः अथवा पाक्षिकं ह्रस्वकार्यम् अत्रापि स्यात्, परन्तु सः नापेक्षितः। अतः कथयति अग्रे व्यवस्थितविभाषया ह्रस्वो नेति उपरि उक्तं खलु। व्यवस्थितविभाषया ह्रस्वो न इति। अत्र तु व्याख्यानमेव शरणम् इति। नाम एषा व्यवस्थितविभाषा वर्तते का? इको ह्रस्वो ञोगालवस्य इत्युक्तं खलु। इङन्तस्य अङ्यन्तस्य ह्रस्वो वा स्यात् उत्तरपदे। व्यवस्थितविभाषाविषये च अस्माभिः बहुधा श्रुतं पठितं च वर्तते। तत्र सन्धिप्रकरणादारभ्य अवङ्स्फोटायनस्य इत्यादि प्रयोगादारभ्य
देवत्रातो गलोग्राः इत्यादि तत्र कारिकाणामपि अस्माभिः पाठः, भाष्योक्तानां कारिकाणामपि पाठः तत्र कृतः। नाम व्यवस्थितविभाषा अर्थात् तादृशी विभाषा या विभाषा लक्ष्यम् अनुसृत्य प्रवर्तते तावदेव। लक्ष्यं यदि विकल्पयुक्तं दृश्यमानं वर्तते तर्हि तत्र विकल्पः तया विभाषया करिष्यते। लक्ष्यं यदि विकल्पयुक्तं नास्ति तर्हि तत्र तस्याः विभाषायाः प्रवृत्तिः न भवति इति एषा एव व्यवस्था इति च एषः विषयः अस्माभिः नवेति विभाषा इत्यत्र पठनसमये अपि यद्यपि कौमुद्यां मूले तु न उच्यते, परन्तु तत्र पालमनोर्मा-व्याख्या पठनसमये अपि विस्तरेण अस्माभिः अयं विषयः पठ्यते। समीचीनम्। अतः व्यवस्थितविभाषया अत्र न भवति। ततः व्याख्यात्रा नाम ह्रस्वः न भवति इति। तर्हि व्याख्यात्रा किमुक्तम्? अत्र तु व्याख्यानमेव शरणं। नाम व्यवस्थितविभाषा अस्याः विभाषायाः, कस्याः विभाषायाः? तदेव इको ह्रस्वो म्योगालवस्य इत्यस्याः विभाषायाः तत्र व्यवस्थितविभाषात्वेन स्वीकारे व्याख्यानं कर्तव्यम् इति व्याख्यानमेव तत्र शरणं भवति इति। कुतः चेत् यतोहि तत्र नाम प्रयोगः तादृशः न दृश्यते इत्यर्थः। कौमुदगन्धीपुत्रः, कौमुदगन्धीपतिः इत्यादिषु ह्रस्वयुक्तः प्रयोगः तादृशः न दृश्यते एव इति कृत्वा तत्र ह्रस्वोऽपि न भवति इत्यर्थः। समीचीनम्। ततः अग्रे कथयति स्यादेतत् इत्यतः अग्रे पठनीयम् अस्ति। इदानीम् अग्रिमः यः विचारः आरप्स्यते, काचित् परिभाषा अस्माभिः पठनीया वर्तते। यद्यपि सर्वोऽपि विषयः अतीव अवधानेन पठनीयः भवति, परन्तु परिभाषास्तु सम्यक् अस्माभिः अवधारणीयाः भवन्ति। यतः उत्तरोत्तरम् अग्रिमेषु प्रकरणेषु अपि आसाम् अपेक्षा भवति, सर्वत्र अपेक्षा भवत्येव। प्रायः अस्मिन् प्रकरणे द्वितीया एषा परिभाषा अस्माभिः पठ्यमाना वर्तते इति अहं चिन्तयामि। पूर्वं तत्र उत्तरपदाधिकारे तत्र तदन्तस्य ग्रहणं न भवति इति हृदयस्य हृल्लेखे दण्डासेषु इत्यत्र पठितं किल अस्माभिः। कथमासीत् परिभाषा? उत्तरपदाधिकारे तदन्तविधिर्नास्ति इति। षड्विंशी परिभाषा तत्र पठिता, सप्तविंशी परिभाषा अत्र पठ्यमाना वर्तते। एवञ्च परिभाषाः अपि क्रमानुसारम् उच्यन्ते कौमुद्याम्। अस्तु, तर्हि स्त्रीप्रत्यये चानुपसर्जनेन इति खलु उच्यते इति परिभाषायाः इदानीम् अवतरणिका अस्माभिः अवगन्तव्या अस्ति। यद्यपि यः कोऽपि विषयः, सूत्रं वा भवतु, सिद्धान्तो वा कश्चन भवतु, सर्वस्यापि अवतरणिका नाम पूर्वपक्षः आदौ सम्यक् बुद्धौ अवधारणीयः भवति। पूर्वपक्षस्य अनवधारणेन अत्र कः विषयः प्रचरति इत्येव नावगम्यते, अथवा किम् अत्र समाहितं, समाधानं च किं कृतम् इत्येव नावगम्यते। अतः अवतरणिकां पश्यन्तु। स्यादेतत् नाम एवं स्यात्, किं स्यात् तद् कथयति। एषा च शैली व्याख्यातुः वर्तते। वयम् ग्रन्थारम्भात् पश्यन्तः स्म एव। किं कथयति? करीशं गोमहिषादिपुरीशं सर्वं मूलात् बोधयन् अस्ति। करीशं गोमहिषादिपुरीशं, करीशं नाम गोः अथवा महिषादयः ये सन्ति जन्तवः, पशवः, तेषां पुरीशं नाम तेषां तदेव मलद्वारात् निर्गम्यमानः तत्र पदार्थविशेषः, गोमयम् इत्यादि व्यवहारं कुर्मः। अतः करीशशब्दस्य सः अर्थः बुद्धौ स्थापनीयः। गवां महिषादीनां च पुरीशस्य करीश इति संज्ञा काचित् भवति। अस्तु, अग्रे उच्यते
करीषगन्ध इव गन्धः यस्य सः करीषगन्धिः। समीचीनं। यथा अस्माभिः उपरि कुमुदगन्धिः इति प्रयोगः साधितः खलु। कुमुदगन्ध इव गन्धः यस्य सः कुमुदगन्धिः, एवमेव करीषगन्ध इव गन्धः यस्य सः करीषगन्धिः। तत्र सप्तम्युपमानपूर्वपदस्य बहुव्रीहिर्वाच्यो वाचोऽत्र वदलोपः इत्यनेन तत्र अवस्था नाम रूपसिद्धिः ज्ञातव्या। सा च रूपसिद्धिः अस्माभिः वारं वारं दृष्टा इति कृत्वा पुनः वक्तव्या इति नास्ति। बहुव्रीहिसमासप्रकरणादारभ्य पश्यन्तः एव स्मः। अस्तु, अग्रे कथयति तस्यापत्यं स्त्री कारीषगन्ध्या। समीचीनं। यथा उपरि साधितम् अस्माभिः कुमुदगन्ध्या इति, तद्वदेव कारीषगन्ध्या इति। तत्र तस्य अपत्यं स्त्री अस्माभिः कुमुदगन्ध्या इति न कौमुदगन्ध्या इति साधितं खलु। अतः अत्र कारीषगन्ध्या इति। कथं तस्यापत्यम् इत्यस्मिन् अर्थे करीषगन्धि इति शब्दात् अणप्रत्ययः। समीचीनम्। अणः स्थाने तदेव सूत्रं पठितमासीत् खलु। यत् सूत्रम् अग्रे पठिष्यते अणयोरनार्षयोर्ग्रूपोत्तमयोः श्यङ्गोत्रे इत्यनेन श्यङ् इति प्रत्ययः। तर्हि का स्थितिः? करीषगन्धी श्यङ्। समीचीनं। करीषगन्धी य आदिवृद्धिः, कारीषगन्धी य भत्वात् धि इत्यस्य इकारलोपः, कारीषगन्ध य अदन्तत्वात् टाप् कारीषगन्ध्या इति लभ्यते। समीचीनं। तर्हि कारीषगन्ध्या इत्यस्य रूपसिद्धिः अस्माभिः स्पष्टतया ज्ञाता। अर्थः च कः अस्य पदस्य इत्यपि ज्ञातम्। इदानीम् अग्रे किं कथयति? परमा चासौ कारीषगन्ध्या च परमकारीषगन्ध्या इति। समीचीनं। तस्याः पुत्रः, अत्र अवधानम् एतत् कुर्वन्तु। एकं विशेषणं दीयमानं वर्तते। कस्य कृते? कारीषगन्ध्या इति पदस्य कृते, अथवा कारीषगन्ध्या या वर्तते तस्याः कृते परमशब्दमादाय विशेषणम् अत्र योज्यमानम् अस्ति। अधुना अत्र विशेषण अवधानं भवतु। अतः तद्विशेषणं यदा प्रदत्तं तदा विग्रहः कः? परमाचासौ कारीषगन्ध्या इति विग्रहे सति कर्मधारयसमासो भवति खलु। सन्महत्परमोत्तमोत्कृष्टाः पूज्यमानैः परम इति शब्दः तत्र पठितः इति कृत्वा। अस्तु, तर्हि कर्मधारये सति किं रूपं लब्धं भवति इति चेत् परमकारीषगन्ध्या इति रूपं लब्धं भवति। अत्र एकम् अवधानं यत् कारयितुम् इच्छामि। अत्र श्यङ् प्रत्ययः अस्माभिः करीषगन्धिशब्दात् कृतः, न तु परमकारीषगन्धिशब्दात् कृतः इति स्मरन्तु। कारीषगन्ध्या इति शब्दनिर्माणात् परम् अस्माभिः अत्र विशेषणपदं योजितं परम इत्यपि बुद्धौ स्थापनीयः अस्ति विषयः। अस्तु, अग्रे कथयति तस्याः पुत्रः। कस्याः पुत्रः? परमकारीषगन्ध्याः पुत्रः इति। तस्याः पुत्रः परमकारीषगन्धीपुत्रः इति भवति। कथं? परमकारीषगन्ध्या पुत्रः इत्यवस्थायां तदेव शङः सम्प्रसारणं पुत्रप्रत्ययोस्तत्पुरुषे इत्यनेन सम्प्रसारणं भवति। य स्थाने ई सम्प्रसारणं सम्प्रसारणाच्च इत्यनेन पूर्वरूपं सम्प्रसारणस्य इत्यनेन इकारस्य दीर्घे सति परमकारीषगन्धीपुत्रः इति प्रयोगः सिद्ध्यति। यथा कौमुदगन्धीपुत्रः इति प्रयोगः साधितः, कौमुदगन्धीपतिः इति च प्रयोगः साधितः। समीचीनम्। एवं तर्हि परमकारीषगन्धीपुत्रः इति प्रयोगः सिद्धः। तर्हि किं कथयति? तस्याः पुत्रः परमकारीषगन्धीपुत्रः इत्यत्रापि शङः सम्प्रसारणं तस्य दीर्घश्चेति स्थितिः उक्तमेव। अयं विषयः उक्तः। शङः सम्प्रसारणं भवति तस्य दीर्घादिकं भवति इति स्थितिः इति रूपं साधितम्। इदञ्च रूपम् अपेक्षितं। किं रूपं? परमकारीषगन्धीपुत्रः इति अयं प्रयोगः इति असौ प्रयोगः अपेक्षितः एव। तत्र उच्यते
अत्र सम्प्रसारणं दुर्लभं, नाम अत्र सम्प्रसारणं भवितुं नार्हति। कुतः सम्प्रसारणं भवितुं नार्हति? तत्र कारणम् उच्यते, तत् सम्यक् अवगन्तव्यं। ततः परं तस्य अवगमनात् परमेव परिभाषायाः अवगमनं स्यात्। किमुच्यते? श्यङः करीषगन्धिशब्दादेव विहितत्वेन गन्ध्याशब्दस्य पूर्वपदस्य श्यङन्तत्वाभावात् प्रत्ययग्रहणे यस्मात् स विहितस्तदादेशतदन्तस्य ग्रहणञ्च इति तदन्तस्य च ग्रहणात् इत्यतः आह। नाम किम् आह? तत्तु पश्चात्। आदौ आपत्तिः का? सा आपत्तिः सम्यक्तया अस्याः पङ्क्तेः अवगमनात् परम् अवगमनेन अस्माभिः अवधारणीया। नाम सम्प्रसारणमेव न भवति इत्युच्यते। एवं खलु? सम्प्रसारणं कस्य उक्तं? श्यङन्तस्य उक्तं। केन उक्तं? श्यङः सम्प्रसारणं पुत्रप्रत्ययोस् तत्पुरुषे इत्यनेन उक्तं। श्यङन्तम् अत्र किम् अस्ति? श्यङन्तं वर्तते कारीषगन्ध्या इति पदम्। एवं खलु? कारीषगन्ध्या इति पदं श्यङन्तं वर्तते, न तु परमकारीषगन्ध्या इति पदं श्यङन्तं वर्तते। अस्माभिः श्यङ् इति प्रत्ययः परमकारीषगन्धि इति करीषगन्धि इत्यस्मात् शब्दात् श्यङ् प्रत्ययः कृतः वर्तते। करीषगन्धि इत्यस्मात्, न तु परमकरीषगन्धि इत्यस्मात् विहितः वर्तते। एवं किल? अपि च श्यङ् प्रत्ययः श्यङ् प्रत्ययः करीषगन्धि इत्यस्मात् शब्दात् तत्र विधीयते। अणियोरनार्षयोरुरूपोत्तमयोः श्यङ्गोत्रे कथं विधीयते? प्रक्रियायाम् अस्माभिः दृष्टमेव। अतः श्यङन्तत्वं कस्य वर्तते? श्यङन्तत्वं वर्तते कारीषगन्ध्या इत्यस्य शब्दस्य, न तु परमकारीषगन्ध्या इत्यस्य शब्दस्य। सम्प्रसारणञ्च कस्य उच्यमानं वर्तते? श्यङन्तस्य उच्यमानं वर्तते। एवं खलु? श्यङन्तं तु कारीषगन्ध्या इति एव पदं वर्तते, न तु परमकारीषगन्ध्या इति पदं श्यङन्तं वर्तते। अतः प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणं। प्रत्ययग्रहणे अत्र कः प्रत्ययः वर्तते? श्यङ् इति प्रत्ययः वर्तते। सः कस्मात् विहितः वर्तते? करीषगन्धि इत्यस्मात् विहितः वर्तते। ततः परं खलु करीषगन्ध्या इति सिद्धम्। अतः श्यङन्तम् अत्र किं ग्राह्यं? कारीषगन्ध्या इत्येव श्यङन्तं ग्राह्यं वा न वा? एवञ्च तत्र श्यङ् प्रत्ययः परमकारीषगन्ध्या अथवा परमकारीषगन्धि इत्यस्मान्न खलु विहितः। अतः परमकारीषगन्ध्या इत्यस्य श्यङन्तत्वं नास्ति। श्यङन्तत्वं नास्ति इति कृत्वा परमकारीषगन्ध्या पुत्र इत्यवस्थायां श्यङः सम्प्रसारणं पुत्रप्रत्ययोस्तत्पुरुषे इत्यनेन सूत्रेण तत्र सम्प्रसारणं न स्यात्। सम्प्रसारणं यदि न स्यात् तर्हि इवर्णः न लभ्येत। इवर्णः यदि न लभ्येत तर्हि तस्य स्थाने सम्प्रसारणस्य इत्यनेन दीर्घोऽपि न स्यात्। अतः परमकारीषगन्धीपुत्रः इति उदाहरणं न सिद्ध्येत्। परमकारीषगन्ध्यापुत्रः इत्येव उदाहरणम् अनिष्टं स्यात्। इष्टं तु वर्तते परमकारीषगन्धीपुत्रः इति। अतः तर्हि कथं परमकारीषगन्धीपुत्रः इत्यत्र? श्यङन्तभिन्ने पदे सत्यपि श्यङन्तभिन्नं पदं किं वर्तते? परमकारीषगन्ध्या पुत्र इति परमकारीष इत्यत्र परमकारीषगन्ध्या इति श्यङन्तम् इत्यस्य श्यङन्तत्वं नास्ति। श्यङन्तत्वं तु कारीषगन्ध्या इत्यस्य एव वर्तते। तत्तु पश्चात् अस्माभिः तत्र परमिति विशेषणं योजितं, कर्मधारयः कृतः, ततः परं परमकारीषगन्ध्या इति तत्र लब्धम्। एवं किल? अतः तत्र उपायः उच्यते।
समीचीनम्। एतावान् पूर्वपक्षः सम्यक्तया बुद्धौ स्थापनीयः। भवताम् अवगमनाय यत्र क्लेशो न स्यात् इति अहं भावयामि। कुतः न स्यात्? यतः स्त्रीप्रत्ययप्रकरणे प्रत्ययग्रहणे यस्मात् सविहितः तदादेस्तदन्तस्य ग्रहणम् इति अस्माभिः विस्तरेण सा परिभाषा पठिता वर्तते। शनस्सम्प्रसारणं पुत्रप्रत्ययोस्तत्पुरुष इति सूत्रस्य विस्तरेण अस्माभिः उदाहरणानि दृष्टानि सन्ति। तस्य अर्थः सर्वोऽपि अस्माभिः विचारितः वर्तते। अतः एतं पूर्वपक्षं सम्यक् बुद्धौ स्थापयन्तु। संस्थाप्य इदानीम् अग्रे समाधानम् अस्ति वक्तव्यं। समीचीनम्। आम्, समाधानं किं वर्तते? इत्यतः आह, अतः कथयति। किं कथयति? स्त्रीप्रत्यये चेति। एवं किल? अपि च इतः पूर्वम् एकां जिज्ञासाम् उपस्थाप्य परिहरामि। इतोपि किञ्चित् शृण्वन्तु। भवन्तः कदाचित् एवं चिन्तयेयुः, नाम तच्चिन्तनं मम बुद्धौ आगतम् अस्ति, अतः भवद्भिः सह शेर् कुर्वन् अस्मि, नाम भवद्भिः सह विचारयन् अस्मि। आदौ कारिषगन्धी पुत्रः इत्येव साधयतु, तदनन्तरं परमिति विशेषणं योजयतु इत्येतत् सत्यं। परन्तु तदा परमिति विशेषणं कस्य भविष्यति? कारिषगन्धी पुत्रः यः वर्तते तस्य भविष्यति। अस्माकं कृते तु परमिति विशेषणं कस्याः अपेक्षितं? कारिषगन्ध्यायाः अपेक्षितं वर्तते। अतः तत्र एवं रीत्या सङ्गतिः कर्तव्या। कदाचित् एतादृशी जिज्ञासा मम अधुनैव बुद्धौ आगता, अतः अधुनैव भवद्भिः सह एतत् कथयन् अस्मि। कारिषगन्धिः पुत्रः इति आदौ साधयतु भोः, दीर्घादिकं कृत्वा तदनन्तरं परमिति योजयतु। परन्तु तथा चेत् परमः कः भविष्यति? पुत्रः भविष्यति। परन्तु परमा का अपेक्षिता? कारिषगन्ध्या अपेक्षिता। अतः तस्याः विशेषणत्वे सति तु कारिषगन्ध्या इति तत्र समासात् पूर्वमेव, नाम पुत्रशब्देन सह समासात् पूर्वमेव तत्र परमिति विशेषणं योजनीयं। ततः परं वक्तव्यं परमकारीषगन्ध्यायाः पुत्रः इति। एवं रीत्या यदि सा शङ्का यथा मयि उत्पन्ना, भवतामपि मनसि यदि उत्पन्ना, तर्हि एवं रीत्या तत्र समाधानम् अवगच्छन्तु। अस्तु, सम्यक् जातम्। अधुनैव मम बुद्धौ कश्चन पक्षः उत्थितः, अधुनैव च मया तस्य समाधानमपि कृतं। प्रकृतमनुसरामः। तर्हि प्रकृते यः पूर्वपक्षः प्रचलति सः तु पूर्वपक्षः बुद्धौ स्थापनीयः एव। समीचीनम्। तर्हि किमुक्तं? नाम भोः श्यङन्तस्य खलु सम्प्रसारणं श्यङन्तत्वं तु कारिषगन्ध्या इत्यस्य खलु परमकारीषगन्ध्या इत्यस्य श्यङन्तत्वं नास्ति, अतः कथं सम्प्रसारणम् इति चेत् तत्र उच्यते स्त्रीप्रत्यये चेति परिभाषा अस्ति। मूले पश्यन्तु, स्त्रीप्रत्यये चानुपसर्जनेन इति। नाम तत्र या परिभाषा पूर्वं पठिता खलु, का परिभाषा? प्रत्ययग्रहणे यस्मात् सविहितः तदादेस्तदन्तस्य ग्रहणम् इत्यस्याः परिभाषायाः तत्र अपवादपरिभाषा एषा भवति। का? स्त्रीप्रत्यये चानुपसर्जनेन इति। नाम उपसर्जनरूपः, नाम अनुपसर्जनरूपः यः स्त्रीप्रत्ययः, यद्यपि विस्तरेण व्याख्यात्रापि अर्थबोधः कारयिष्यते, सरलतया वदन् अस्मि। अस्तु, ततः अपि पूर्वं परिभाषायाः पदविभागं पश्यामः। स्त्रीप्रत्यये, स्त्रीप्रत्यये इति सप्तम्यन्तं पदं, च अव्ययपदम्, अनुपसर्जनेन, अनुपसर्जने इति सप्तम्यन्तं, न उपसर्जनम् अनुपसर्जनं, तस्मिन् अनुपसर्जने न अनुपसर्जनम् इत्यस्य उपसर्जनम् अनुपसर्जनम् इत्यस्य चापि अर्थं भवन्तः सुष्ठु जानन्ति। तत्र स्त्रीप्रत्ययेषु तत्र अनुपसर्जनात् इति अधिकारः यः आरभ्यते, तस्य अधिकारस्य कः अर्थः इति अस्माभिः स्फुटं ज्ञायते। प्रथमानिर्दिष्टं समासो उपसर्जनम् इत्यत्र विद्यमानम् उपसर्जनत्वं भिन्नम्, अत्र विद्यमानो उपसर्जनत्वं भिन्नम् इत्यपि वयं जानीमः। भवतु तर्हि स्त्रीप्रत्यये च अनुपसर्जने न इति पदविभागः दृष्टः।
किं कथयति नाम अस्य अर्थं कथयति पश्यन्तु। अधः पश्यन्तु। श्यङः स्त्रियां विहितत्वात् सः स्त्रीप्रत्ययः। श्यङ् इति स्त्रियां विहितः, एवं खलु, स्त्रियाम् इति अधिकारे विहितः। केन? अणियोरनार्षयोरुरूपोत्तमयोः श्यङ्गोत्रे इति खलु। तत्र च स्त्रीप्रत्यये इदं नाम स्त्रीप्रत्ययप्रकरणे इदं सूत्रम् आगतं वा? चतुर्थाध्यायस्य प्रथमपादस्य 7-8-सप्ततितमं सूत्रं भवति। नैव, एतदग्रे पठितं वर्तते। स्त्रीप्रत्ययप्रकरणे इदं त्यक्तं वर्तते खलु। कः अर्थः तस्य? गोत्रे यौ अणियौ विहितौ अनार्षौ तदन्तयोः प्रातिपदिकयोः गुरूपोत्तमयोः स्त्रियान् शङादेशो भवति इति। आमां, तद्धितेषु पठिष्यते। एतावता तत्सूत्रं न पठितं वर्तते, परन्तु अत्र तु सामान्येन तस्य स्मरणं कृतम्। अस्तु, अणस्थाने श्यङ् भवति इत्युक्तं, तावदेव। विस्तरेण तु तद्धितेषु अस्य पठनम् अस्माभिः करिष्यते। भवतु नाम। एवं तर्हि किं कथयति नाम परिभाषायाः अर्थम् अपि युक्त्या बोधयन् अस्ति अस्माकं कृते व्याख्याता। किं कथयति? श्यङः स्त्रियां विहितत्वात् सः स्त्रीप्रत्ययः, नाम स्त्रियाम् इत्यस्मिन् अधिकारे अयं प्रत्ययः विहितः, अतः अयं स्त्रीप्रत्ययो भवति। भवतु। ततश्च स्त्रीप्रत्यये चानुपसर्जनेन इति परिभाषया तदादिनियमाभावात्, तदादिनियमः केन क्रियते? तदेव प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणम्, अर्थात् नाम तत्र करीषगन्धी इति शब्दात् श्यङ् प्रत्ययः खलु विहितः, अतः श्यङन्तं तदादिः भवति, तदन्तं च भवति। नाम श्यङन्तं किं? यस्य आदौ करीषगन्धी इति शब्दः वर्तते, यस्य अन्ते नाम करीषगन्धिसहितः श्यङ् प्रत्ययः तत्र तदन्तत्वेन गृह्यते। एवं खलु, सा परिभाषा पूर्वं पठिता अस्ति, अतः भवन्तः जानन्ति। कथयति इति परिभाषा। अपि च न तु परमकरीषगन्धी अथवा परमकारीषगन्ध्या इति श्यङन्तं नास्ति। कुतः? यतः प्रत्ययः कस्मात् विहितः वर्तते? प्रत्ययः विहितः वर्तते करीषगन्धी इत्यस्मात्, न तु परमकरीषगन्धी इत्यस्मात्। अतः श्यङन्तम् अत्र कारीषगन्ध्या इत्येव, न तु परमकारीषगन्ध्या इति श्यङन्तम् इति विषयः। समीचीनं। तर्हि कथयति इति परिभाषया। अपि च यः पक्षः उपस्थापितः, नाम या समस्या अवतरणिकायां या समस्या अस्माभिः उत्थापिता वर्तते तामपि बुद्धौ स्थापयन्तु। नाम परमकारीषगन्ध्या इत्यत्र सम्प्रसारणं न स्यात्। कुतः? परमकारीषगन्ध्या इत्यस्य श्यङन्तत्वाभावात्। श्यङन्तत्वं तु कारीषगन्ध्या इत्यस्य एव। अस्तु, तर्हि किं कथयति इति परिभाषया तदादिनियमाभावात्, नाम एतया परिभाषया तदादिनियमस्य प्रतिषेधः क्रियते। मया पूर्वमुक्तमेव यत् स्त्रीप्रत्यये चानुपसर्जनेन इति परिभाषा प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणम् इति परिभाषायाः प्रतिषेधविधायिका परिभाषा वर्तते। अतः एव मूले अपि उक्तं खलु इति तदादिनियमप्रतिषेधात् परमकारीषगन्धीपुत्रः, परमकारीषगन्धीपुत्रः इत्येव उदाहरणं साधनीयं वर्तते। परन्तु तत्र तदादिनियमः यः विधीयते प्रत्ययग्रहणे यस्मात् स विहितः इत्यनया परिभाषया, तस्याः बाधः खलु आदौ कर्तव्यः। ततः परम् अत्र सम्प्रसारणस्य प्रवृत्तिः भविष्यति। समीचीनं। किं कथयति? पुनः आगच्छन्तु तत्रैव। ततश्च स्त्रीप्रत्यये चानुपसर्जनेन इति परिभाषया त्यदादिनियमाभावात् परमकारीषगन्ध्या शब्दोऽपि श्यङन्त एव इति तत्र सम्प्रसारणे दीर्घे च परमकारीषगन्धिपुत्र इति रूपमिति भावः अवगम्यते। यदा नाम अत्र कः अर्थः इति चेत्, यदा तत्र
प्रत्ययग्रहणे तदादेस्तदन्तस्य ग्रहणम् इत्यनयाः परिभाषायाः स्त्रीप्रत्यये च अनुपसर्जनेन नाम अनुपसर्जनभूते स्त्रीप्रत्यये गम्यमाने तत्र न किन्न प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणं न इति यदा उक्तं भवति केन स्त्रीप्रत्यये च अनुपसर्जनेन इत्यनेन नाम इत्यनेन यदा अयं प्रतिषेधः कृतः भवति तर्हि परमकारीषगन्ध्या पुत्रः इत्यवस्थायां परमकारीषगन्ध्या इति पदमपि तत्र ष्यङन्तमेव भवति। भवतु नाम तत्र विहितः आसीत् अस्माभिः ष्यङ् प्रत्ययः केवलात् करीषगन्धिशब्दात्, परन्तु परमिति विशेषणे योजिते सत्यपि इदानीं परमकारीषगन्ध्या इति समग्रमपि परमसहितमपि समग्रमिदं पदं ष्यङन्तत्वं भजते। कुतः? यतः यः निर्बन्धः कृतः आसीत् प्रत्ययग्रहणे यस्मात् विहितस्तदादेस्तदन्तस्य ग्रहणं सः निर्बन्धः अधुना अपगतः। कुतः? निषेधवशात् स्त्रीप्रत्यये चानुपसर्जने न इति निषेधबलात्। अतः अधुना परमकारीषगन्ध्या इत्यपि पदं ष्यङन्तमेव अस्ति इति कृत्वा तत्र ष्यङः सम्प्रसारणं पुत्रप्रत्ययोस्तत्पुरुष इत्यनेन सूत्रेण प्रकृते सम्प्रसारणं भवत्येव। सम्प्रसारणानन्तरं सम्प्रसारणाच्च इत्यनेन पूर्वरूपे सति इकारः लभ्यते एव। इकारस्य च सम्प्रसारणस्य इत्यनेन सूत्रेण दीर्घः अपि भवत्येव। अतः परमकारीषगन्धीपुत्रः इति दीर्घ ईकारयुक्तः गन्धी इति गन्धी इत्यत्र दीर्घ ईकारयुक्तः प्रयोगः परमकारीषगन्धीपुत्रः इत्यपि भवत्येव इति अभिप्रायः अस्ति अत्र कथनस्य। समीचीनम्। अग्रे किं कथयति तत् पश्यन्तु। इयं परिभाषा ष्यङः सम्प्रसारणम् इति प्रकृतसूत्रे भाष्ये पठिता। ष्यङः सम्प्रसारणं पुत्रप्रत्ययोस्तत्पुरुषे तत्र एषा निषेधपरिभाषा पठिता का? स्त्रीप्रत्यये चानुपसर्जने न इत्यत्र। समीचीनम्। अत्र च यः स्त्रीप्रत्ययः वर्तते परमकारीषगन्ध्याः पुत्रः इति ष्यङ् यः विहितः वर्तते सः ष्यङ् नाम कारीषगन्ध्या इत्यत्र विहितः यः ष्यङ् कारीषगन्ध्या इत्यस्मिन् विहितः यः ष्यङ् सः ष्यङ् अनुपसर्जनः एव, उपसर्जनरूपः न। एवं खलु? उपसर्जनं नाम गौणरूपो न, मुख्यः एव सः। आं समासात् परं पुत्रबोधः भवति, सः भिन्नः विषयः, परन्तु कारीषगन्ध्या इत्यस्मिन् पदे तु तत्र नाम करीषिवगन्धिः यस्य करीषिवगन्धः यस्य करीषगन्धिः तस्य अपत्यार्थे अत्र ष्यङ् इति यः विहितः वर्तते सः तु अनुपसर्जनरूपः एव। स्त्रीप्रत्ययः ष्यङ् इति उपसर्जनरूपः न। अतः एव अनुपसर्जने एतादृशे स्त्रीप्रत्यये गम्यमाने तत्र सम्प्रसारणं भवति, अपि च तदादिनियमस्य बाधो भवति इति तदेव उक्तं खलु मूले। इति तदादिनियमप्रतिषेधात् परमकारीषगन्धिः पुत्रः इति इत्यत्र सम्प्रसारणादिकं भवति इत्यर्थः। समीचीनम्। अग्रे किं कथयति तत् पश्यामः। कथयति उपसर्जने तु तदादिनियमान् नेह नाम उपसर्जनरूपः यदि क्वचित् स्त्रीप्रत्ययः पठ्यमानः वर्तते एषः कः ष्यङ् तत्र तु त्यदादिनियमः भवत्येव। तत्र त्यदादिनियमनिषेधो न क्षन्तव्यः, त्यदादि न तदादि। तत्र तु तदादिनियमः भवत्येव, तत्र तदादिनियमनिषेधो न। कुतः तत्र तदादिनियमनिषेधो न? यतः अनुपसर्जने एव त्यदादिनियमनिषेधः उक्तः इत्यपि स्मर्तव्यम्। स्त्रीप्रत्यये च अनुपसर्जने न, अनुपसर्जने रूपे अनुपसर्जनभूते स्त्रीप्रत्यये सत्येव तत्र तदादिनियमप्रतिषेधः। यथा परमकारीषगन्धीपुत्रः इत्यत्र कारीषगन्ध्या इत्यत्र विद्यमानः यः ष्यङ् सः अनुपसर्जनरूपः न तु उपसर्जनरूपः।
अतः तत्र तदादिनियमस्य निषेधात् सम्प्रसारणं प्रवर्तते एव। परन्तु उपसर्जनरूपः यत्र अयं तत्र तु तदादिनियमो न भवति इति। अतः कथयति उपसर्जने तु तदादिनियमात्, नाम तत्र तु तदादिनियमः भवत्येव। अतः न इह न इह तत्र सम्प्रसारणं न। क्व न? अतिकारीषगन्ध्यपुत्रः। तर्हि कथम् अत्र विद्यमानस्य श्ण्यन्तस्य कारीषगन्ध्या इति शब्दस्य उपसर्जनत्वं वर्तते, गौणत्वं वर्तते। तदस्माभिः इदानीम् उदाहरणं दृष्ट्वा अस्ति द्रष्टव्यं। समीचीनं? किं कथयति पश्यन्तु। तत्र अनुपसर्जनग्रहणस्य प्रयोजनम् आह। नाम स्त्रीप्रत्यये चानुपसर्जनेन इत्यत्र अनुपसर्जनम् इति ग्रहणं कुतः कृतं? तस्य प्रयोजनमाह उपसर्जने त्विति। अग्रे कथयति कारीषगन्ध्याम् अतिक्रान्तः अतिकारीषगन्ध्यः। तत्र अत्यादयः क्रान्ताद्यर्थे द्वितीयया इत्यनेन वार्तिकेन समासः तत्पुरुषे यद्वार्तिकं पठितं तेन सह समासो भवति। का स्थितिः जायते? कारीषगन्धी अति इति विग्रहः खलु। प्रातिपदिकसंज्ञा समासः प्रातिपदिकसंज्ञा सुब्लुक्। कारीषगन्ध्या अति इत्यस्य पूर्वनिपातः अतिकारीषगन्ध्या उपसर्जनह्रस्वः नाम गोस्त्रियोरुपसर्जनस्य इत्यनेन इत्यर्थः। कारीषगन्ध्य एवं किल, कारीषगन्ध्य इति सिद्ध्यति। कथयति अग्रे तस्य पुत्रः अतिकारीषगन्ध्यपुत्रः इति। कस्य? कारीषगन्ध्यस्य पुत्रः। एवं खलु। कारीषगन्ध्यशब्दः उपसर्जनह्रस्वत्वं विधाय खलु निर्मितः अस्माभिः। कारीषगन्ध्या इति तु अस्माभिः पूर्वं यथा प्रक्रिया दृष्टा तद्वदेव कारीषगन्ध्या एतावत्पर्यन्तं तु रूपसिद्धिः पूर्वदेव कर्तव्या। श्यङ् प्रत्ययान्ता रूपसिद्धिस्तु पूर्ववदेव साधनीया। ततः परम् अयं विचारः क्रियमाणः वर्तते। एवं किल। कारीषगन्ध्याम् अतिक्रान्तः अतिकारीष गन्ध्य इति प्रयोगः भवति। तत्र उक्तमेव अत्यादयः क्रान्ताद्यर्थे द्वितीयया इत्यनेन समासे उपसर्जनह्रस्वः अतिकारीषगन्ध्य इति शब्दः लभ्यते। तस्य पुत्रः अतिकारीषगन्ध्यपुत्रः इत्युच्यते। तत्र कथयति अग्रे अत्र स्त्रीप्रत्यये इति समासे नैव अत्र स्त्रीप्रत्यये तदादिनियमः न इति निषेधो न भवति। स्त्रीप्रत्ययः कः? अत्र श्यङ् इति वर्तते। नाम स्त्रीप्रत्यये सति तदादिनियमः इति निषेधो न भवति। कुतः? अनुपसर्जने एव स्त्रीप्रत्यये तस्य निषेधस्य प्रवृत्तेः। नाम अनुपसर्जने यथा परमकारीषगन्धीपुत्र इत्यत्र गन्ध्या इति अनुपसर्जनरूपम् आसीत् खलु। अतः तत्रैव तस्य प्रवृत्तिः भवति। कस्य? स्त्रीप्रत्यये तदादि स्त्रीप्रत्यये चानुपसर्जने न इति यः नियमः पठितः सः नियमः अत्र न प्रवर्तते। अग्रे कथयति श्यङ् त्वयं, नाम अत्र विद्यमानः यः श्यङ् सः स्त्रीप्रत्ययोऽत्र उपसर्जन एव। नाम स्त्रीप्रत्ययः वर्तते सत्यं, परन्तु उपसर्जनरूपः वर्तते। तत्र कारीषगन्ध्य नाम येन कारीषगन्ध्यायाः अतिक्रमणं कृतं, कारीषगन्ध्याम् अतिक्रान्तः सः तत्र कश्चन जनः बुध्यते, न तु कारीषगन्ध्या बुध्यते। अवगम्यते? कारीषगन्ध्यायाः बोधः न जायते इति कृत्वा तस्याः अत्र उपसर्जनत्वं न तु अनुपसर्जनत्वम् अर्थात् गौणत्वम् इत्यर्थः। समीचीनम्। अतः किं कथ्यते श्यङ् त्वयं स्त्रीप्रत्ययः अत्र उपसर्जनः एव। अतः तत्र कथयति अग्रे अतः तत्र तदादिनियमसत्वात्, नाम तदादिनियमः प्रवर्तते एव।
कः तदादिनियमः? प्रत्ययग्रहणे यस्मात् स विहितः तदादेः इत्यादि नियमः यः पठितः तस्य नियमस्य तु अत्र प्रवृत्तिः भवत्येव। अतः नियमसत्वात् अतिकारीषगन्ध्यशब्दः नैव श्यङन्तः। अत्र अतिकारीषगन्ध्यशब्दः श्यङन्तः नास्ति, परन्तु कारीषगन्ध्य इति शब्दः एव तत्र श्यङन्तः ग्राह्यः। समीचीनम्। अतः गन्धशब्दः यः अतिकारीषगन्ध्य इति शब्दः यः वर्तते सः श्यङन्तः नास्ति इति कृत्वा सम्प्रसारणमपि न भवति इत्यर्थः। अतः अधिकारीषगन्ध्यपुत्रः इत्येव, न तु अतिकारीषगन्धीपुत्रः इति। अतः उपसर्जनत्वम् अनुपसर्जनत्वं च बुद्धौ संस्थाप्य अस्माभिः तत्र अस्याः परिभाषायाः नाम निषेधपरिभाषायाः प्रवृत्तिः भवति कर्तव्या। अस्तु, एतावान् विचारः कृतः। इदानीम् अस्य विचारस्य बुद्धौ स्थापनं तु भवताम् अध्येतॄणाम् अधीने वर्तते, अतः भवन्तः पश्यन्तु। इति एतावान् विषयः एव अस्माकम् अद्यतनपाठे पठितो भवति। तत्र समयपरिधिः समाप्तिमागात् इति कृत्वा अत्रैव च अस्माभिः उपसंह्रियते। एवञ्च मङ्गलं मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च समासाश्रयविधिप्रकरणस्य दशम एष पाठः समाप्तिं गतः। सर्वेभ्यः श्रोतृभ्यः नमः।